वक्रतुंड महाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्ये सर्वदा। विनायकं गुरुं भानुं ब्रह्मा विष्णु ईश्वर सरस्वतीं प्रणम्य तु सर्वकार्यार्थसिद्धे अस्तु। ध्येय मंत्रं भवत्सु कः कारयिष्यति। आप लोगों में से किसी को ध्येय मंत्र याद है? ध्येय मंत्र पूनम भगिनी भवती वदिष्यति। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतिमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतिमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानुमाहुतं मन्ये वन्दे संस्कृतिमातरम् वन्दे संस्कृतिमातरम्। धन्यवाद महोदय। धन्यवादः, बहु उत्तमः। तो इदानीं वयम् एकं लघुगीतं शृणुमः, तत्पश्चात् कक्षायां पठिष्यामः। सर्वे ध्यान। बहु सरलं गीतम् अस्ति। नमो नमः सर्वेभ्यः। एकः शृगालः वनं गच्छति। एकः शृगालः वनं गच्छति। पिपासा तस्य बुभुक्षा पिपासया बुभुक्षया वनं गच्छति। सः वनं गच्छति। किमपि न लभते। तत्र गच्छति किमपि न लभते। इतोऽपि गच्छति किमपि न लभते। इतोऽपि गच्छति किमपि न लभते। श्रान्तः जायते खिन्नः जायते। सः श्रान्तः जायते खिन्नः जायते। किं च करोति सः किं च करोति। किं च करोति सः किं च करोति। वामतः पश्यति दक्षिणतः पश्यति। अग्रतः पश्यति पृष्ठतः पश्यति। वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति। स्वेदः जायते तृषा जायते। तस्य स्वेदः जायते तृषा जायते। किं च पश्यति सः किं च पश्यति। किं च पश्यति सः किं च पश्यति। पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम्।
पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् उपरि उपरि लतासु दृश्यते च तत्फलम् उपरि उपरि लतासु दृश्यते च तत्फलम् अनुक्षणं तन्मुखे रसः जायते अनुक्षणं तन्मुखे रसः जायते किं च करोति सः किं च करोति किं च करोति सः किं च करोति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति स्वेदः जायते श्रमः जायते तस्य स्वेदः जायते श्रमः जायते किं कथयति सः किं कथयति किं कथयति सः किं कथयति आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् इत्येवं कथयति सः पलायते इत्येवं कथयति सः पलायते इत्येवं कथयति सः पलायते अस्तु, भवन्तः गीतस्य अर्थं ज्ञातवन्तः खलु? आप लोगों को इस महोदय। गीत का अर्थ समझ में आया? अस्तु, अस्मिन् गीते एकस्य शृगालस्य कथा अस्ति। अत्र एकः शृगालः अस्ति, सः बुभुक्षितः अस्ति। बुभुक्षितः इत्युक्ते भूखा। तत्पश्चात् सः इतस्ततः गच्छति। मम ध्वनि आगच्छति? मेरी आवाज आ रही है आप लोगों को? हाँ महोदय, ध्वनि आगच्छति। हाँ महोदय। सः सर्वत्र भ्रमति, परन्तु कुत्रापि जलम् इत्यादिकं किमपि न प्राप्नोति। अनन्तरं सः द्राक्षाफलं पश्यन्ति। द्राक्षाफलम् इत्युक्ते अंगूर। सः बहुवारम् उत्पतति। उत्पत्ति मतलब उछलता है बहुत बार, परन्तु द्राक्षाफलम् इतोपि दूरं भवति, सः द्राक्षाफलानि न प्राप्नोति। अन्तिमे सः कथयति अनन्तरं यत् आम्लं द्राक्षाफलम् आम्लं आम्लं द्राक्षाफलम् अर्थात अंगूर खट्टे हैं। एवं उक्त्वा सः गच्छति। अस्तु, अद्य वयम् एकवचनं बहुवचनं पठिष्यामः। सर्वेभ्यो नमो नमः। भवतां सर्वेषां पुनः पुनः कक्षायां स्वागतम्। गतदिवसे वयं क्रियापदानि पठितवन्तः। इदानीं मम स्क्रीन् दृश्यते वा? अस्तु। हाँ महोदय। बालकः गच्छति, बालकः पठति, बालकः पठति, बालकः खादति, बालकः पिबति, बालकः क्रीडति। यदि हम स्वयं कुर्मः चेत् अहं गच्छामि, अहं पठामि, अहं लिखामि,
अहं खादामि, अहं पिबामि, अहं क्रीडामि। अस्तु, यदा वयं निवेदनं कुर्मः अथवा कस्यापि कृते आज्ञां ददामः तदा किं वदामः? भवान् गच्छतु, भवान् पठतु। स्त्रीलिङ्ग मध्ये भवती गच्छतु, भवती पठतु, भवती लिखतु, भवती खादतु, भवती पिबतु, भवती क्रीडतु, भवान् क्रीडतु। एवं वयं संस्कृत भाषायां निवेदनं कुर्मः। ति अस्य स्थाने तु इति योजयामः। गच्छतु, पिबतु, लिखतु, खादतु। गतदिवसे भवन्तः मम कृते बह्व्यः आज्ञाः दत्तवन्तः। पुनः अपि वयम् अभ्यासं करिष्यामः। समयः गतदिवसे वयं पठितवन्तः। कः समयः इदानीं? 5 वादनं, 6 वादनं, 7 वादनं। वादनम् इति योजयामः। सर्वप्रथमं तु संख्यायाः ज्ञानं भवेत्। 1 2 3 4 5 6 7 8 9 10 11 12 बजे अस्य संस्कृतभाषायां भवति वादनम्। 1 वादनं, 2 वादनं, 3 वादनं, 4 वादनं, 5 वादनं, 6 वादनं, 7 वादनं, 8 वादनं, 9 वादनं, 10 वादनं, 11 वादनं, 12 वादनम् इति वयं वदामः। तत्पश्चात् वयं सपाद 6 वादनं, सपाद 8 वादनं, सवा इत्युक्ते सपाद, सपाद 9 वादनं, सपाद 11 वादनम् इति वयं वदामः। पुनः पौने 1 सार्ध 6 वादनं, सार्ध 8 वादनं, सार्ध 7 वादनं, सार्ध 9 वादनं, सार्ध 10 वादनं, सार्ध 12 वादनं, सार्ध इति वयं वदामः। अस्तु, पौने पादोन 6 वादनं, पादोन 8 वादनं, पादोन 7 वादनं, पादोन 11 वादनं, पादोन 10 वादनम्। अस्तु, एवं वयं वदामः। समयः इत्युक्ते वादनं सपाद यथा 6 वादनं, सपाद 6 वादनं, सार्ध 6 वादनं, पादोन 6 वादनम्। एवं प्रकारेण समयस्य ज्ञानं भवति। भवन्तः वक्तुं शक्नुवन्ति गतदिवसे वयम् अभ्यासं कृतवन्तः। पुनः ध्यानपूर्वकं पश्यन्तु भवन्तः। अहं कमपि नाम स्वीकृत्य वदिष्यामि एषः कः इति। तब भवन्तः ध्यानपूर्वकं पश्यन्तु। बालकः, वैद्यः, अश्वः, कन्दुकः, स्यूतः। चषकः, वृक्षः, चमसः, कण्डोलः, दीपः। अस्तु, अग्रे चलामः। वैद्या, बालिका, उत्पीठिका, पेटिका, अवकरिका, स्थालिका, शाटिका, छुरिका, नर्तकी, जननी, कूपी, घटी, दूरवाणी, द्रोणी, कर्तरी। पुनः नपुंसकलिंग मध्ये कथं वदामः? छत्रं, क्रीडनकं, मित्रं, वस्त्रं, शीतकं, पुष्पं,
फलं पर्णं व्यजनं वाहनम्। अस्तु, एतावत्पर्यन्तं वयं गतदिवसे पठितवन्तः। इदानीं वयम् एकवचनस्य तथा बहुवचनस्य अभ्यासं कुर्मः। भवन्तः ध्यानपूर्वकं शृण्वन्तु। युवकः, कः? युवकः, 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 युवकाः, के? युवकाः, युवकः, युवकाः। आरक्षकः, कः? आरक्षकः, आरक्षकाः, के? आरक्षकाः, आरक्षकः, आरक्षकाः। वैद्यः, वैद्यः, वैद्याः, वैद्यः, वैद्याः। पाचकः, कः? पाचकः, पाचकाः, पाचकः, पाचकाः। अस्तु, वृक्षः, कः? वृक्षः। अस्तु, बहुवचने किं भविष्यति? वृक्षाः। वृक्षाः, वृक्षः, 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 वृक्षाः। स्यूतः, स्यूताः। अस्तु, स्यूतः, स्यूताः। एकवचनं बहुवचनं। तर्हि आरक्षकः, आरक्षकाः। अर्चकः, अर्चकाः। छात्रः, छात्राः। मार्गः, मार्गाः। आसन्दः, आसन्दाः। ग्रामः, ग्रामाः। एवं एक वचनं बहुवचनं भवति। महोदय। आम्, वदतु। अर्चक किम? अर्चकः पूजा करने वाला। अर्चक किम नाम हिंदी भाषा में? पूजकः, पुजारी। आम। यः अर्चनां करोति सः अर्चकः। अस्तु, अभि तिवारी महोदय अस्ति कक्षायाम्। अभि तिवारी। युवकः, अस्य बहुवचने किं भविष्यति? अभि। अस्तु, दुर्गेश जोशी महोदयः, युवकः अस्य बहुवचने किं भविष्यति? वदन्तु। भवन्तः संकोचं कथं कुर्वन्ति? अशुद्धं भवति चेत् भवतु, वदन्तु। गिरिजा भगिनी भवती वदतु। युवकः, गिरिजा। युवकाः। आम्, युवकः, युवकाः। बहु सरलमस्ति। गोविंद कुमार मिश्रा महोदयः, धावकः। धावकः बहुवचने किं भविष्यति? धावकाः। धावकाः। बहु सरलमस्ति। हेमराज महोदयः, छात्रः। छात्रः। छात्राः। आम्, उत्तमं। जितेन्द्र सेन महोदय, गर्धभः। आं महोदय, गर्दभः। गर्दभाः। अस्तु, धन्यवादः। तर्हि एकवचनं बहुवचनम् एवं भवन्ति। अग्रे चलामः। ज्योति पारिक भगिनी भवती वदतु। गायकः, गायिकाः। गायकाः। उत्तमम्। इदानीं पश्यन्तु। शिक्षिका, का? शिक्षिका, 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 शिक्षिका। शिक्षिकाः, काः? शिक्षिकाः। बालिका, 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 बालिकाः। काः? बालिकाः। माला, मालाः। कपाटिका, कपाटिकाः। वैद्या,
वैद्याः, आरक्षिका आरक्षिकाः, महिला महिलाः, स्थालिका स्थालिकाः, पेटिका पेटिकाः, शाटिका शाटिकाः। अस्तु, शिक्षिका ज्योति भगिनी, शिक्षिका अस्य किं भविष्यति बहुवचने? शिक्षिकाः। आम्, उत्तमं। कनक भगिनी भवती वदतु। गायिका गायिकाः। आम्, उत्तमं। तर्हि गायिका गायिकाः, शिक्षिका शिक्षिकाः। स्त्रीलिङ्ग मध्ये केवलं पृष्ठे अन्तिमे भवन्तः विसर्ग योजयन्तु, बहुवचनं भवति। अग्रे ध्यानपूर्वकं पश्यन्तु। जननी जनन्यः, जननी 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 जनन्यः, पुत्री पुत्र्यः, पुत्री पुत्र्यः, नर्तकी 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 नर्तक्यः, नर्तकी नर्तक्यः, तपस्विनी तपस्विन्यः, तपस्विनी तपस्विन्यः, द्रोणी का द्रोणी द्रोण्यः, एषा का भवन्तः जानन्ति वा? लेखनी लेखनी। लेखनी बहुवचने लेखन्यः, लेखन्याः अंकनी अंकन्यः, घटी घट्यः, नदी नद्यः, नगरी नगर्यः, कर्तरी कर्तर्यः। अस्तु, दीर्घ इकारांत शब्दाः ये भवन्ति तत्र पृष्ठे इ अस्य स्थाने यः इति योजयामः। दीर्घ इकारांत जो स्त्रीलिंग के शब्द होते हैं उनकी ई की जगह पर यह जोड़ देते हैं तो एक वचन से बहुवचन हो जाता है। तो घटी इत्युक्ते घट्यः, बहुवचने घट्यः, नदी नद्यः, नगरी नगर्यः, गृहिणी गृहिण्यः, कूपी कूप्यः, लेखनी लेखन्यः इति वयं वदामः। इदानीं पश्यन्तु। पुष्पं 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 पुष्पाणि, पुष्पं पुष्पाणि, कंकणं कंकणानि, फलं फलानि फलं फलानि, फलं फलानि, करवस्त्रं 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 करवस्त्राणि, करवस्त्रं करवस्त्राणि। अस्तु, वस्त्रं वस्त्राणि, फेनकं फेनकानि, फेनकम् इत्युक्ते साबुन्, स्नान फेनकम् इति वदामः वयं। फेनकानि किं भवति बहुवचने? फेनकं फेनकानि। मित्रं मनोज जैन महोदय, मित्रं मित्राणि अस्तु, मित्राणि मित्रं मित्राणि। गृहं अस्य किं भवति? गृहाणि गृहाणि आम्। प्राणि मेघा भगिनी भवती वदतु। छत्रं मेघा, छत्रं छत्राणि। नरेंद्र महोदय, पुस्तकम् अस्य बहुवचने किं भविष्यति? पुस्तकं पुस्तकानि पुस्तकानि आम्, उत्तमं। पुस्तकं पुस्तकानि, फलकं फलकानि, व्यजनं व्यजनानि इति वयं वदामः। पवन महोदय माइक म्यूट करोतु कृपया। पवन प्रधान महोदय। एकवचनं बहुवचनं भवन्तः ज्ञातवन्तः। छात्रः छात्राः, महिला महिलाः, नदी नद्यः, फलं फलानि, त्रिषु लिङ्गेषु एवं भवति। इदानीं सः अस्य प्रयोगं कृत्वा एकवचनं बहुवचनं कुर्मः। सः बालकः ते बालकाः, सः बालकः
ते बालकाः। के बालकाः? ते बालकाः। एकवचने सः, बहुवचने ते। सः वैद्यः, ते वैद्याः। के वैद्याः? ते वैद्याः। सः आरक्षकः, ते आरक्षकाः। सः अर्चकः, बहुवचने किं भविष्यति? ते अर्चकाः। ते अर्चकाः। सः छात्रः, ते छात्राः। ते छात्राः। सः शिक्षकः, ते शिक्षकाः। अस्तु। प्रिया कुमावत भगिनी, सः गायकः। ते गायकाः। अस्तु। पीयूषा भगिनी, सः लेखकः। पीयूषा। अस्तु। प्रियांशु शर्मा, सः लेखकः। ते लेखकाः। ते लेखकाः। बहु उत्तमं। राधिका भगिनी, सः धावकः। ते धावकाः। ते धावकाः। अस्तु। सः ते इति वयं वदामः। पुल्लिङ्गे ध्यानपूर्वकं पश्यन्तु। इदानीं स्त्रीलिङ्ग मध्ये बालिका, का बालिका, सा बालिका, ताः बालिकाः, सा बालिका, ताः बालिकाः, ता ताः, सा शिक्षिका, ताः शिक्षिकाः, सा वैद्या, ताः वैद्याः, सा आरक्षिका, ताः आरक्षिकाः। काः आरक्षिकाः? ताः आरक्षिकाः। राधिका शर्मा भगिनी, सा तंत्रज्ञा, ताः तंत्रज्ञाः। अस्तु। रेणु शर्मा, सा महिला, ता महिलाः। ताः महिलाः। अस्तु। सलोनी श्रीवास्तव, सा पाचिका, ताः पाचिकाः। ता पाचिकाः। अस्तु। सा ताः पुल्लिङ्ग मध्ये सः ते, सः बालकः, ते बालकाः। स्त्रीलिङ्ग मध्ये सा महिला, ताः महिलाः। अस्तु। सा गृहिणी, का गृहिणी? सा गृहिणी, ताः गृहिण्यः, सा गृहिणी, ताः गृहिण्यः। सा भगिनी, ताः भगिन्यः, सा भगिनी, ताः भगिन्यः। सा जननी, ताः जनन्यः। सा नर्तकी, ताः नर्तक्यः। सुनीता शर्मा, सा अभिनेत्री, बहुवचने किं भविष्यति? हाँ महोदय, ताः अभिनेत्र्यः। ताः अभिनेत्र्यः। उत्तमं। वन्दना, सा तपस्विनी, ताः तपस्विनः। ताः तपस्विन्यः। लिप्तिरेखा भगिनी, सा देवी, लिप्तिरेखा, ताः देव्यः। ताः देव्यः। आम्, उत्तमं। ताः देव्यः। आम्, उत्तमं। सा ताः, सा महिला, ताः महिलाः, सा भगिनी, ताः भगिन्याः। स्त्रीलिङ्ग मध्ये सा ताः इति भवति। अग्रे चलामः। तत् पुस्तकं, तत् पुस्तकं, तानि पुस्तकानि, तानि पुस्तकानि, तत् पुस्तकं, तानि पुस्तकानि। तत् पुष्पं, तानि पुष्पाणि, तत् तानि, तत् एकवचनं, तानि बहुवचनं। तत् पुष्पं, तानि
पुष्पाणि। कानि पुष्पाणि? तानि पुष्पाणि। तत्फलं? तानि फलानि। तत्पर्णं? तानि पर्णानि। तत्वाहनं? तानि वाहनानि। तत्यन्त्रं? तानि यन्त्राणि। तत्चक्रं? तानि चक्राणि। अस्तु। प्रिया कुमावत्, तत्मित्रं बहुवचने किं भविष्यति? प्रिया? तानि मित्राणि। तानि मित्राणि। आम्, उत्तमम्। प्रियांशु शर्मा, तत्गृहं बहुवचने किं भविष्यति? तत्गृहं। तानि गृहाणि। अस्तु। अभि तिवारी, तत् व्यजनम् अस्य बहुवचनं किं भविष्यति? तानि व्यजनानि। तानि व्यजनानि। तानि व्यजनानि। आम्, उत्तमं भगिनी। तत् तानि। इदानीं सर्वेषां पश्यन्तु, सः बहुवचने किं भवति? ते। सः ते। पृच्छामः कः? के। कः बालकः? के बालकाः इति वयं पृच्छामः। सा ताः। सा बालिका ताः बालिकाः। सा भगिनी ताः भगिन्यः। का बहुवचने किं भवति? काः। का भगिनी काः भगिन्यः। तत्फलं? तानि फलानि। किं फलं? कानि फलानि। यत्र वयं प्रश्नं पृच्छामः तत्र अस्माकं भाषायाः भावः अपि प्रश्नात्मकः भवेत्। किं फलं? कानि फलानि। अस्तु, अवगतवन्तः सर्वे? अग्रे चलामः। यहाँ तक सबको समझ में आ गया? अस्तु। ते बालकाः। ते के? ते बालकाः। एते वैद्याः। एषः वैद्यः। एते वैद्याः। ताः शिक्षिकाः। एताः नर्तक्यः। ताः शिक्षिकाः। एताः नर्तक्यः। ताः एताः। तानि कंकणानि। एतानि पुष्पाणि। तानि कानि? तानि कंकणानि। एतानि कानि? एतानि पुष्पाणि। अस्तु। सः ते। सः बालकः। ते बालकाः। यदि बालक पास में तो एषः बालकः बहुवचने एते बालकाः। एषः एते। सा महिला ताः महिलाः। एषा महिला एताः महिलाः। तत्फलं? तानि फलानि। एतत् फलं? एतानि फलानि इति वयं वदामः। भवन्तः स्क्रीनशॉट स्वीकरोतु। आप लोग स्क्रीनशॉट ले सकते हो, लिख सकते हो इनको, क्या आप भूल जाएं तो। सः ते। एषः एते। सा ताः। एषा एताः। तत् तानि। एतत् एतानि। पृच्छामः चेत् कः? के। का काः। किं कानि। भवान् भवन्तः। भवती भवत्यः। अस्तु, एकवारं प्रयोगं कुर्मः। भवान् छात्रः। अस्तु, भवान् छात्रः। भवन्तः छात्राः। भवान् छात्रः। भवान् छात्रः। भवन्तः छात्राः। भवती छात्रा। भवती छात्रा। भवत्यः छात्राः। भवत्यः छात्राः। अहं शिक्षकः। वयं शिक्षकाः। अहं लेखकः। वयं लेखकाः। अस्तु।
दुर्गेश जोशी महोदयः अहं देशभक्तः बहुवचने किं भविष्यति? अहं देशभक्तः। वयं देशभक्ताः। वयं देशभक्ताः। अस्तु, गिरिजा भगिनी भवती वदतु। अहम् आरक्षकः। वयम् आरक्षकाः। वयम् आरक्षकाः। अस्तु, हेमराज महोदय अहं लेखकः। वयं लेखिकाः। वयं लेखकाः। जगदीश शर्मा महोदय अहम् अर्चकः। वयम् अर्चकाः। वयम् अर्चकाः। आम् उत्तमम्। बहुवचने भवानस्य भवति भवन्तः। भवान् गायकः, भवन्तः गायकाः। भवान् छात्रः, भवन्तः छात्राः। तर्हि ध्यानपूर्वकं भवन्तः एकवारं स्मरणं कुर्वन्तु। भवान् भवन्तः, भवती भवत्यः, अहं वयम्। अस्तु, एते के भवन्तः इदानीं भवन्तः वदिष्यन्ति। भवतां कृते प्रश्नः अस्ति। आरक्षकाः सन्ति, बहवः आरक्षकाः सन्ति। तो कनक भगिनी भवती वदतु। एताः आरक्षकाः। एते आरक्षकाः। एषः एते, एते आरक्षकाः। अस्तु माधुरी भगिनी एते के? माधुरी गुप्ता नास्ति ध्यानं। कनक भवती वदतु। एते के? जी महोदय। एते के? एते मैदूर गायकाः। एते गायकाः। एते गायकाः। आम्। अस्तु मनोज जैन एते के? नृत्यके। एते नर्तकाः। एते वाद्य। नर्तकाः। एते नर्तकाः। आमाम् उत्तमम्। निशि अरोरा एते के? एते नर्तकाः। नर्तकानाम् अग्रे एते आरक्षकाः। आसन्दाः। एते एते आसन्दाः। आसन्दाः। अस्तु आसन्दाः। आम्। पूनम भगिनी भवती वदतु। एते के? एते चषकाः। आम् एते चषकाः। जलं पिबामः वयम्। अस्तु प्रिया कुमावत एते के? प्रिया भगिनी। एते सूताः। स्यूताः। सूताः न स्यूताः। एते स्यूताः। स्यूताः। अस्तु प्रियांशु शर्मा एते के? प्रियांशु शर्मा। अस्तु एते राधिका। वैद्याः। राधिका भगिनी एते के? एते वैद्याः अथवा एते चिकित्सकाः। चिकित्सकः, चिकित्सकाः। रेणु शर्मा। एते शिक्षकाः। आम् चिकित्सकाः। रेणु शर्मा एते के? एते वृक्षाः। एते वृक्षाः। अस्तु वृक्षः, वृक्षाः। आम्। सतीश प्रजापति एताः काः? अहं वक्तुं न वदे। आम् भवती वदतु। एताः गायिकाः। एतान् गायिकाः। गायिकाः है ना सर्वाः। गायिकाः। एताः गायिकाः। अस्तु एताः काः? सीमा भगिनी। महिलाः। एताः महिलाः। अस्तु शिवास तृप्ति एताः काः? एता अभिनन्ताः। एताः तन्त्रज्ञाः। अभियन्ताः अपि वक्तुं शक्नुमः। एताः तन्त्रज्ञाः। तन्त्रं जानाति इति तन्त्रज्ञः। स्त्रीलिङ्ग मध्ये तन्त्रज्ञा, बहुवचने तन्त्रज्ञाः।
सोनल एताः काः? एताः शिक्षिकाः। न, छात्राः। एताः छात्राः। सारी छात्राः। अस्तु, सुनीता शर्मा एताः एक्सक्यूज मी काः? सर, एक्सक्यूज मी सर। आं वदतु। सर शिक्षकाः टीचर होता है ना? हाँ, शिक्षक शिक्षिका टीचर होता है और छात्र है छात्रा ठीक है सर। स्टूडेंट होते हैं। वंदना एताः काः? एताः एताः स्थालिकाः। अस्तु, एताः काः? एताः वर्तिकाः। वर्तिका है ना, अगरबत्ती को हम वर्तिका बोलते हैं, और मोमबत्ती को सिक्त वर्तिका। एता पेट सकता है ना? वर्तिकाः। एताः काः? यशस्वी एताः? एताः छुरिकाः। एताः छुरिकाः। एताः काः? एताः इष्टिकाः। इष्टिकाः। एताः देव्यः। एताः टीकाः। एताः काः? एताः नर्तक्यः। नर्तक्यः। अस्तु, एताः पुत्र्यः। पुत्री पुत्र्यः। मनोज जैन महोदयः एताः काः? द्रोणी। एताः द्रोण्यः। एता द्रोण्याः। आम्, एताः द्रोण्यः। एताः जनन्यः। जनन्यः। कूप्यः। एताः एताः वेलन्यः। वेलन्नी वेलन्यः। एताः घट्यः। अस्तु, इदानीं ध्यानपूर्वकं शृण्वन्तु। आरक्षकः अस्ति। कः अस्ति? आरक्षकः अस्ति। आरक्षकाः सन्ति। आरक्षकः अस्ति। आरक्षकाः सन्ति। वैद्यः अस्ति। वैद्याः सन्ति। कः अस्ति? वैद्यः अस्ति। के सन्ति? वैद्याः सन्ति। शिक्षकः अस्ति। शिक्षिकाः सन्ति। शिक्षकाः सन्ति। वृक्षः अस्ति। वृक्षाः सन्ति। स्यूतः अस्ति। स्यूताः सन्ति। अस्ति सन्ति। अस्तु, शिक्षिका अस्ति। आं महोदय। शिक्षिकाः सन्ति। छात्रा अस्ति। छात्राः सन्ति। माला अस्ति। मालाः सन्ति। कपाटिका अस्ति। कपाटिकाः सन्ति। जननी अस्ति। जनन्यः सन्ति। पुत्री अस्ति। पुत्र्यः सन्ति। अस्ति सन्ति। अस्तु, भवन्तः एकमेकं वाक्यं वदन्तु। देवेन्द्र महोदयः अस्ति सन्ति इति योजयित्वा एकं वाक्यं वदतु। यथा महिला अस्ति महिलाः सन्ति, छात्रा अस्ति छात्राः सन्ति, कमपि एकं। देवेन्द्र। महिलाः अस्ति छात्राः सन्ति। महिला अस्ति छात्राः सन्ति। महिलाः सन्ति इति वक्तुं शक्नोमि। अस्तु अस्तु। महिलाः सन्ति। एकं वाक्यं वदतु। शिक्षिका अस्ति। शिक्षिकाः सन्ति। आम, उत्तमं। पुनिका गोस्वामी, सभी का नंबर आएगा। भवन्तः सर्वे एकमेकं वाक्यं चिन्तयन्तु। पुनिका गोस्वामी। नर्तकी अस्ति। नर्तक्यः सन्ति। आम। माधुरी गुप्ता। मनोज जैन। आम, वदतु महोदय। किमस्ति? शिक्षिका अस्ति। छात्राः सन्ति। आमाम्, उत्तमं। मेघा, भवती वदतु। किं? पुष्पमस्ति। पुष्पाणि सन्ति। कमपि एकं। निशि। आम्, मेघा। पत्रम् अस्ति। सन्ति। पत्राणि सन्ति। उत्तमं।
जननी अस्ति जनन्याः सन्ति। बहु उत्तमं। पवन महोदयः। पीयूषा गौतम भगिनी। अस्ति आम् शिक्षिकाः सन्ति। आम् उत्तमम्। गायिका अस्ति गायकाः सन्ति। आम् बहु उत्तमं। पूनम पूनम महाभागा। कूपी अस्ति कूप्यः सन्ति। उत्तमं। प्रीति। प्रीति प्रिया। आं वदतु। एकं वाक्यं वदतु। दूरवाणी अस्ति बहुवचने किं भविष्यति? दूरवाण्यः दूरवाण्यः सन्ति। अस्तु धन्यवादः। एवं वयं वाक्यानि वदामः। अस्ति सन्ति, पत्रमस्ति पत्राणि सन्ति, छात्रः अस्ति छात्राः सन्ति, से अस्ति ते सन्ति। सः अस्ति ते सन्ति। धन्यवादः। प्रीति भगिनी माइक म्यूट करोतु। अस्तु इदानीं वयं कति अस्य अभ्यासं कुर्मः। शिक्षकाः सन्ति। कति शिक्षकाः सन्ति? 5 शिक्षकाः सन्ति। कति शिक्षकाः सन्ति? क्षम्यतां 5 शिक्षकाः सन्ति। शिक्षकाः न वैद्याः वैद्याः सन्ति। स्यूताः कति स्यूताः सन्ति? 8 स्यूताः सन्ति। 8 स्यूताः सन्ति। कति वृक्षाः सन्ति? 6 वृक्षाः सन्ति। कति चषकाः सन्ति? 6 चषकाः सन्ति। अस्तु। कति उत्पीठिकाः सन्ति? कति उत्पीठिकाः सन्ति? 5 उत्पीठिकाः सन्ति। उत्तमं। कति कपाटिकाः सन्ति? 4 कति सिक्थवर्तिकाः सन्ति? 7 सिक्थवर्तिकाः सन्ति। उत्तमं। कति स्थालिकाः सन्ति? 6 स्थालिकाः सन्ति। अस्तु। कति अङ्कन्यः सन्ति? 9 अङ्किन्यः सन्ति। कति कूप्याः सन्ति? 7 कूप्याः सन्ति। कति द्रोण्याः सन्ति? 6 द्रोण्याः सन्ति। उत्तमं। कति दूरवाण्यः सन्ति? 5 दूरवाण्यः सन्ति। तर्हि वयं कति इति वयं वदामः। किं वदामः? कति। अस्तु। एकस्मिन् मासे कति दिनानि भवन्ति? एकस्मिन् मासे कति दिनानि भवन्ति? 30 दिनानि 30 दिनानि 30 दिनानि भवन्ति। अस्तु। एकस्मिन् पक्षे कति दिनानि भवन्ति? 15 दिनानि भवन्ति। एकस्मिन् पक्षे 15 दिनानि भवन्ति। 15 अस्तु। भवन्ति। एकस्मिन् सप्ताहे कति दिवसाः भवन्ति? 7 दिवसाः भवन्ति। सप्ताहे 7 दिवसाः भवन्ति। कति अस्य प्रयोगं भवन्तः ज्ञातवन्तः। कति इसका प्रयोग अपन कैसे करते? कति अर्थात कितने। कति जनाः, कति बालकाः, कति स्यूताः। अस्तु। सतीश प्रजापति भवतः गृहे कति जनाः सन्ति? सतीश प्रजापति महोदय भवतः गृहे कति जनाः सन्ति? प्रियांशु शर्मा राधिका शर्मा भवतः गृहे कति जनाः सन्ति? किं महोदय प्रश्न? आं प्रश्नः अस्ति। भवतः मम गृहे 4 जनाः सन्ति। भवत्याः 4 जनाः सन्ति। 4 जनाः सन्ति। एवं वयं प्रयोगं कुर्मः। तो अद्य भवन्तः एकवचनं बहुवचनं ज्ञातवन्तः।
महिला महिलाः, सा महिला ताः महिलाः, एषा महिला एताः महिलाः, बालकः बालकाः, सः बालकः ते बालकाः, एषः बालकः एते बालकाः। अस्तु, फलं फलानि, तत् फलं तानि फलानि, एतत् फलं एतानि फलानि। किं फलं पृच्छामश्चेत् कानि फलानि। अस्तु, तत्पश्चात् भवती भवत्यः, भवती गायिका भवत्यः गायिकाः, भवती छात्रा भवत्यः छात्राः। अहं वयम्, अहं शिक्षकः वयं शिक्षकाः। भवती गायिका अस्ति भवत्यः गायिकाः सन्ति, अस्ति सन्ति। अहं शिक्षकः अस्मि वयं शिक्षकाः स्मः। अहं देशभक्तः अस्मि वयं देशभक्ताः स्मः। अहं लेखकः अस्मि वयं लेखकाः स्मः। एतेषां सर्वेषां बिन्दूनां ज्ञानम् अद्य वयं कृतवन्तः। श्वः वयं क्रियापदानि पठिष्यामः। गच्छति गच्छन्ति, हसति हसन्ति। एतेषाम् अभ्यासं वयं श्वः आगामि कक्षायां करिष्यामः। अस्तु, इदानीम् अहम् एकं श्लोकं श्रावयामि, तत्पश्चात् एकां कथां श्रावयामि। मम ध्वनिः श्रूयते वा? अस्तु, एकः अस्तु, सर्वप्रथमं श्लोकं वदामि, तत्पश्चात् कथाम्। आं ध्यानपूर्वकं शृण्वन्तु। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः, तस्मात् तदेव वक्तव्यं वचने का दरिद्रता। प्रियवाक्यप्रदानेन सर्वे जनाः तुष्यन्ति। यदि वयं प्रियवाणीं वदामः, मधुरां वाणीं वदामः, चेत् सर्वे जनाः प्रसन्नाः भवन्ति। संसारे वशीकरणस्य मन्त्रमस्ति। वशीकरणार्थम् अन्यमन्त्रस्य आवश्यकता नास्ति। भवन्तः प्रियवाणीं वदन्तु, सर्वे जनाः भवतां वशे भविष्यन्ति, वशीकरणं भविष्यन्ति, सर्वे प्रसन्नाः भविष्यन्ति। अतः तस्मात् तदेव वक्तव्यम्। अतः अस्माभिः प्रियवाणी एव वक्तव्या। वचने का दरिद्रता, वचने कापि दरिद्रता न आगच्छति। धनं ददामश्चेत् दरिद्रता आगच्छति, परन्तु यदि वयं प्रियवाणीं वदामः, मधुरां वाणीं वदामः, चेत् कापि दरिद्रता न आगच्छति, न भवति। हिंदी भाषा में अर्थ एवं अस्ति, प्रिय मधुर वाणी बोलने से संसार के सभी लोग प्रसन्न हो जाते हैं। इसलिए हमें हमेशा प्रिय वाणी ही बोलना चाहिए। वशीकरण एक मंत्र है, तज दे वचन कठोर, तुलसी भीतर बाहर से उपजत चहुँ ओर। वचन तस्मात् तदेव वक्तव्यम, इसलिए हमें प्रिय वाणी ही बोलना चाहिए। वचने का दरिद्रता, बोलने में किसी भी प्रकार की कोई भी गरीबी नहीं आती। अस्तु, इदानीम् एकां कथां शृणुमः। स्क्रीन दृश्यते वा संगणकस्य? आप लोगों को दिखाई दे रहा है ना? न महोदय। न महोदय, किमपि न। न महोदय, स्क्रीन् न दृश्यते। अस्तु महोदय मास्तु। क्षम्यतां क्षम्यतां, पुनः प्रयासं करि। इदानीं दृश्यते? आम् महोदय। महोदय। एकस्मिन्
वने एकः सिंहः आगतवान्। सः सिंहः बहु धूर्तः आसीत्। सः तत्र पशूनां हत्यां करोति, तान् खादति। अनेन सर्वे पशवः बहु दुःखिताः व्यथिताः सञ्जाताः। सर्वे मिलित्वा एकां चर्चां कृतवन्तः, किं करणीयम् इति। सर्वे सिंहस्य सम्मुखे गत्वा उक्तवन्तः, भो सिंह महाभागः, भवान् वनराजः अस्ति, भवान् तु राजा अस्ति, तर्हि भवान् कथम् अस्मान् प्रतिदिनं मारयन्ति, अस्मान् हन्ति? वयं भवतः कृते प्रतिदिनं एकम् एकं पशुं प्रेषयामः, अतः भवान् प्रतिदिनं सर्वेषां पशूनां हत्यां न करोतु इति सर्वे पशवः प्रार्थनां कृतवन्तः। सिंह उक्तवान्, आम्, बहु उत्तमम्, अहं विना कारणं कमपि पशुं न खादिष्यामि। एवं प्रकारेण प्रतिदिनं सिंहस्य पार्श्वे एकः पशुः गच्छति स्म। एकदा शशकः गतवान्। शशकः जानन्ति भवन्तः? एषः शशकः। सिंहः शशकं भक्षणार्थम् आगतवान्। शशकः उक्तवान्, तिष्ठतु महाराज, तिष्ठतु, एका प्रार्थना अस्ति। सिंहः उक्तवान्, मूर्खः, त्वं तु विलम्बेन आगतः, द्वितीयं का प्रार्थना तव? शशकः वदति, भो महाराजः, भवान् सदृशः एकः अन्य अपि सिंहः अस्मिन् वने आगतः। भवान् सदृशः अन्यः सिंहः अपि अस्मिन् वने आगतः, तर्हि एव विलम्बः सञ्जातः। उक्तवान्, मूर्खः मिथ्या वदति। कुत्र अस्ति सः सिंहः द्वितीयः? शशकः वदति, भवान् मया सह आगच्छतु, अस्मिन् कूपे अस्ति, पश्यतु, अस्मिन् कूपे अस्ति। सिंहः पश्यति। सिंहः कूपे स्वच्छायां दृष्ट्वा तस्योपरि मारणार्थं कूर्दति, परन्तु तत्र तु अन्य द्वितीयः कोऽपि सिंहः नास्ति। सः सिंहः तस्मिन् कूपे पतित्वा मृत्युं प्राप्नोति, तस्य मरणं भवति। अनेन शशकः आगत्य एतां सूचनां सर्वान् प्रति कथयति। सर्वे पशवः प्रसन्नाः, मोदमयाः, हर्षिताः, एवं सर्वे आनन्देन क्रीडन्ति। अस्तु, तर्हि कथायाः अर्थः एवम् अस्ति, अस्माभिः बुद्ध्याः प्रयोगः करणीयः। बुद्ध्याः प्रयोगेण वयं संकटेषु स्वरक्षां कर्तुं शक्नुमः। कथायाः अर्थं ज्ञातवन्तः खलु? आप सभी को? अस्तु, धन्यवादः। कल्याणमन्त्रं वदामः। श्वः भवन्तः सर्वे आगच्छन्तु। भवन्तः सर्वे धन्यवादस्य अर्हाः सन्ति। प्रतिदिनं कक्षायाम् आगच्छन्ति। सर्वे मिलित्वा कल्याणमन्त्रं वदिष्यामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति। धन्यवादः सर्वेभ्यः। नमो नमः। शुभरात्रि सर्वेषां कृते। नमो नमः महोदय, शुभरात्रि। नमो नमः। श्वः पुनः मिलामः समयेन। शुभरात्रि महोदय। नमो नमः महोदय। नमो नमः भगिनी।